इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। भारतेन अद्य अलास्कायां डोनाल्ड ट्रम्प व्लादिमीर पुतिनयोः मध्ये सम्पन्नस्य शिखरसम्मेलनस्य स्वागतं कृतम्। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य नवदिल्ल्यां दक्षिणकोरियायाः स्वकीय समकक्षेण चो ह्यून इत्यमुना सह द्विपक्षीयोपवेशनं साधितवान्। प्रधानमन्त्री नरेन्द्रमोदी श्वः नवदिल्ल्यां प्रायः 11,000,000,000 द्वयोः राष्ट्रिय राजमार्गपरियोजनयोः उद्घाटनं करिष्यति। जम्मूकश्मीरस्य किश्तवाड़ जनपदस्य छिसौती ग्रामे साहाय्योद्धारकार्यं सजवं प्रचलति। अपि च अखिले हि देशे अद्य भगवतः श्रीकृष्णस्य जन्मोत्सवाख्यः जन्माष्टमी पर्व महोल्लासेन समाचर्यते। अथ वार्ताः विशदीकृत्य। भारतेन अद्य अलास्कायाम् अमेरिकी राष्ट्रपतिनः डोनाल्ड ट्रम्पस्य, रूसस्य राष्ट्रपतिनः व्लादिमीर पुतिन इत्यस्य च मध्ये सम्पन्नस्य शिखरसम्मेलनस्य स्वागतं कृतम्। एकस्मिन् वक्तव्ये भारतस्य विदेशमन्त्रालयेन शान्तिवार्तायाः प्रशंसा कृता। सहैव प्रोक्तं यत् संवादः कूटनीतिश्च समुदयस्य मार्गं प्रशस्तीकुरुतः। मन्त्रालयेन अग्रे कथितं यत् विश्वेन यूक्रेन संघर्षस्य विरामः आकाङ्क्षते। अमेरिकी राष्ट्रपतिना परामृष्टं यत् रूस यूक्रेन देशौ युद्धसमापनाय सन्धिविषये विचारयेताम्। शुक्रवासरे अलास्कायां व्लादिमीर पुतिन इत्यमुना सह घण्टात्रयात्मकम् उपवेशनं विधाय डोनाल्ड ट्रम्पः एतत् प्रख्यापितवान्। यूक्रेनस्य राष्ट्रपतिना वोलोदिमीर जेलेन्स्की इत्येषः प्रोक्तवान् यत् सः सोमवासरे वाशिंग्टन नगरे ट्रम्पेन सह मिलिष्यति। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य नवदिल्ल्यां दक्षिणकोरियायाः स्वकीय समकक्षेण चो ह्यून इत्यमुना सह द्विपक्षीयोपवेशनं साधितवान्। अस्य वर्षस्य अप्रैल मासे पहलगामे दुरापन्नस्य आतंकवादाक्रमणस्य दक्षिणकोरियापक्षतः कृतनिन्दासन्दर्भे विदेशमन्त्रिणा डॉक्टर एस जयशंकरेण तत्रत्य विदेशमन्त्रिणे चो ह्यून इत्यस्मै कार्तज्ञं प्रकटितम्। अद्य नवदिल्ल्यां श्री ह्यून इत्यमुना सहोपवेशने डॉक्टर जयशंकरः कोरियायाः राष्ट्रियमुक्तिदिवसमालक्ष्य उद्घाटनभाषणे दक्षिणकोरियायाः विदेशमन्त्रिणे शुभकामनां प्राकल्पयत्। अवसरेऽस्मिन् तयोः मध्ये रक्षा सुरक्षा व्यापार अर्थनीति जनसम्बन्धाञ्च समेत्य बहवः विषयाः विचारिताः। मन्त्रिणा प्रोक्तं यत् तयोः मध्ये हिन्दप्रशान्तक्षेत्रयोः सहैव वर्तमानवैश्विकघटनाक्रमानालक्ष्य विचारविनिमयः समजायत। प्रधानमन्त्री नरेन्द्रमोदी श्वः नवदिल्ल्यां प्रायः 11,000,000,000 द्वयोः राष्ट्रिय राजमार्गपरियोजनयोः उद्घाटनं करिष्यति। एतासु परियोजनासु द्वारका एक्सप्रेसवे, दिल्लीखण्डः सहैव नगरीय विस्तारमार्गस्य द्वितीयभागः इत्येताः सम्मिलिताः सन्ति। प्रधानमन्त्री कार्यालयेन एकस्मिन् वक्तव्ये उक्तं यत् एताः परियोजनाः राजधान्यां जनसम्मर्दस्य अपचयार्थं सहैव यातायातसौविध्याय च विकासिताः सन्ति। एतासाम् उद्देश्यं तावत् दिल्ल्याः पार्श्ववर्तिक्षेत्रेषु यातायातसौख्यं सहैव यात्रायां समयपरिरक्षणं, यातायातावरोधस्य च समाधानम् इत्येतानि सन्ति। अस्मिन्नवसरे प्रधानमन्त्री एकां जनसभामपि सम्बोधितवान्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट् इत्यत्र अथ न्यूज़ ऑन AIR मोबाइल ऐप इत्यत्रापि उपलब्धो भविष्यति। जम्मूकश्मीरस्य किश्तवाड़ जनपदे साहाय्योद्धारकार्यं सजवं प्रचलति। राष्ट्रियापत्विमोचनबलं, राज्यापत्विमोचनबलं, सैन्यबलं च समेत्य MI वायुयानं तत्रत्य साहाय्योद्धारकार्याय उपस्थिताः सन्ति। ध्यातव्यमस्ति यत् अस्यां घटनायां 60 जनाः मृताः, शताधिकजनाः व्रणिताश्च। प्रधानमन्त्रिणा नरेन्द्रमोदिना जम्मूकश्मीरस्य उपराज्यपालेन मनोज सिन्हावर्येण तथा मुख्यमन्त्रिणा
उमर अब्दुल्ला इत्यनेन सह जम्मूकश्मीरस्य किश्तवाड़ क्षेत्रे मेघस्फोटस्य जलप्लावनस्य च स्थितिविषये वार्तालापः विहितः। सममेव केन्द्रीयमन्त्रिणा जितेन्द्रसिंहेन तत्र गत्वा स्थितेः विषये संज्ञानं विहितम्। अखिले हि देशे अद्य भगवतः श्रीकृष्णस्य जन्मोत्सवाख्यः जन्माष्टमी पर्व महोल्लासेन समाचर्यते। अवसरेऽस्मिन् समेऽपि श्रीकृष्णभक्ताः भगवतः सपर्यायै मन्दिरेषु सश्रद्धम् एकत्रिताः सन्ति। देशव्यापिनः सहस्रशाः देवालयाः पुष्पैः अलङ्कृताः। परम्परानुसारञ्च विभिन्नस्थलेषु प्रदर्शिन्यश्च प्रदर्श्यन्ते। उत्तरप्रदेशराज्यस्य मथुरावृन्दावननगरयोः श्रीकृष्णजन्मोत्सवाय भक्ताः सर्वतोभावेन सज्जाः सन्ति। अवधेयमिदं यत् श्रीकृष्णजन्मभूमिमन्दिरे भगवतः श्रीकृष्णस्य 25,200-500तमाय जन्मोत्सवाचरणाय महान् जनसमुदायः मथुरायां समागतो विद्यते। मुख्यमंत्री योगी आदित्यनाथोऽपि अद्य श्रीकृष्णजन्मोत्सवे समागत्य श्रीकृष्णजन्मभूमिमन्दिरे पूजार्चनां व्यदधात्। हमारे कान्हा के प्रति श्रद्धा का भाव रखता है उन सबको मैं आज की इस पावन तिथि की हृदय से बधाई देता हूं और उन सब के लिए अभी मैं श्री कृष्ण कन्हैया के श्री चरणों में ही प्रार्थना करके आया हूं कि उनके जीवन में शुभ और मंगल ही मंगल हो, ये कृपा उनकी सदैव बनी रहे। अत्रावसरे मुख्यमंत्री योगी आदित्यनाथः 45,600 कोटिरूप्यकाणां 18,100 परियोजनानां लोकार्पणं शिलान्यासं च अकरोत्। गुजरात राज्यस्य सर्वाधिकप्रतिष्ठिते द्वारकाधीशमन्दिरे सहैव डाकोर शामलाजी मन्दिरं समेत्य सर्वेषु श्रीकृष्णदेवालयेषु अद्य जन्माष्टमी पर्व महता हर्षेण दृढश्रद्धया च परिपाल्यते। राष्ट्रियराजधान्याः नोएडा प्रभृतिषु बहुषु स्थलेषु जन्माष्टम्याः भव्यायोजनाय जनाः सोत्साहेन नगराणि भूषयन्ति। दिल्ल्याः मुख्यमन्त्री रेखा गुप्ता इत्येषा अवसरेऽस्मिन् ईस्ट ऑफ कैलाशस्थे इस्कॉन मन्दिरे पूजार्चनाम् अकरोत्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः प्रधानमन्त्री नरेन्द्र मोदी च श्रीकृष्णजन्माष्टमी पर्वणः देशविदेशेषु च निवसद्भ्यः समेभ्यः भारतीयेभ्यः शुभकामनां प्रकल्पितवन्तौ। अवसरेऽस्मिन् राष्ट्रपतिना प्रोक्तं यत् श्रीकृष्णेन समेभ्यः प्राणिभ्यः धर्मानुसारं कर्तव्यपालनाय मार्गः बोधितः। तया सर्वेऽपि नागरिकाः श्रीकृष्णेन उपदिष्टमार्गानुसरणाय सम्प्रार्थिताः। अत्रावसरे प्रधानमन्त्री नरेन्द्र मोदी जनानां जीवने ऊर्जा उत्साहयोः प्रवर्धनाय भगवन्तं श्रीकृष्णं न्यवेदयत्। देशः अद्य पूर्वप्रधानमन्त्रिणे श्री अटल बिहारी वाजपेयी महाभागाय सप्तम्यां पुण्यतिथौ सश्रद्धं श्रद्धाञ्जलिं समर्पयति। अत्रावसरे राष्ट्रपतिः द्रौपदी मुर्मुः प्रधानमन्त्री नरेन्द्र मोदी च राष्ट्रियराजधान्यां सदैव अटल इति नामाख्ये समाधिस्थले वाजपेयी महोदयाय पुष्पाञ्जलिम् अयच्छताम्। अवसरेऽस्मिन् केन्द्रीयमन्त्री राजनाथसिंहः, जेपी नड्डा, किरण रिजिजुः, गजेन्द्रसिंह शेखावतः, लोकसभाध्यक्षः ओम बिरला इत्येते उपस्थिताः आसन्। 18,200 अगस्तमासस्य 16 दिनाङ्के सः दिवङ्गतः। असौ त्रिवारं देशस्य प्रधानमन्त्रिपदम् अवहत्। 15,200 वर्षे सः भारतस्य सर्वोच्चनागरिकसम्मानेन भारतरत्नेनापि सम्मानितः। भारतीय ऋतुविज्ञानविभागेन आगामिनोः दिवसद्वयोः कोङ्कण गोवानगर्योः केषुचित् स्थलेषु अत्यधिक तीव्रवृष्टेः अनुमानं प्रकटितम्। आकाशवाण्या सह संवादे ऋतुविज्ञानविभागस्य वरिष्ठः वैज्ञानिकः डॉक्टर आर.के. जेनामणिः प्रोक्तवान् यत् मुम्बई, गोवा, ओडिशा, छत्तीसगढ़, गुजरात, आन्ध्रप्रदेशेषु चाद्य प्रचण्डवृष्टिः सम्भाव्यते इति वार्ताः।